अग्ना विष्णु सजोषसेमा वर्धन्तु वाङ्गिरः द्युम्नैर्वाजेभिरागतम् वाजश्च मे प्रसवश्च मे प्रयतिश्च मे प्रसितिश्च मे धीतिश्च मे कृतश्च मे स्वरश्च मे श्लोकश्च मे श्रावश्च मे श्रुयश्च मे ज्योतिश्च मे सुवश्च मे प्राणश्च मे बाणश्च मे व्यानश्च मे यशश्च मे चित्तम् च मआधीतम् च मे वाक्च मे मनश्च मे चक्षुश्च मे श्रोत्रम् च मे रक्षश्च मे बलम् च महोजश्च मे सखश्च मआयुश्च मे जरा च आत्मा च मे तनोश्च मे शर्म च मे वर्म च मे च मे स्थानि च मे पुरोगुंसि च मे शरीराणि च मे ज्येष्ठ्यम् च महाधिपत्यम् च मे मन्यश्च मे भामश्च मे मश्च मे म्भश्च मे धेमा च मे महिमा च मे परिमा च मे प्रथिमा च मे भस्मा च मे द्राभुजा च मे वृद्धम् च मे वृद्धिश्च मे सत्यम् च मे श्रद्धा च मे जगच्च मे धनम् च मे वसश्च मे कृषिश्च मे क्रीडा च मे मोदश्च मे जातम् च मे जनिष्यमानम् च मे सोक्तम् च मे सुकृतम् च मे वित्तम् च मे